वन्दे पद्मकरां प्रसन्नवदना सौभाग्यदां भाग्यदा हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषिता भक्ताभीष्टफलप्रदाम् हरिहर सेविता पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि ह्यम् ओ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिका वाचं पद्मालयाम् पद्मां शुचिं स्वाहां सुधां सुधाम् धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टाम् विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कातां कामाक्षी क्रोधसम्भवा अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभा अशोकामृतां लिप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्मनाभप्रियां रमा पद्ममाला ध रामेवं पद्मिनी पद्मगन्धिनी पुण्यगन्धा सुप्रसन्न चतुर्भुजा चन्द्ररूपा इन्दिरां इन्दुशीतलाम् आह्लाद जननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्यनाशिनीं प्रीतिपुष्करिणीं शान्ताम् शुक्लमाल्याम् वराम् श्रियम् भास्करीं बिल्वनिलयां वरारोहां यशस्विनी वसुन्धरा उदाराङ्गा हरिं हेम मालिनी धन सिद्धिं श्रय सूम्यां शुभप्रदाम् नृपवेश्म वरलक्ष्मीं वसुप्रदाम् शुभारां हिरण्यप्राकाराम् समुद्रतनयां जयां नमामि मङ्गला देवीं विष्णुपक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रिताम् दारिद्र्यध्वंसीं देवीं सर्वोपद्रववारिणीं नवदुर्गा विष्णु शिवात्मिका त्रिकालज्ञान नमामि भुवनेश्वरी लक्ष्मीं क्षीरसमुद्रराज धनयां श्रीरङ्गधामेश्वरी दासीभूत समस्त देव वनितां कुरा श्रीमल्मन्द कटाक्ष विभव ब्रह्मेन्द्र गङ्गाधरा त्वां त्रैलोक्य कुटुम्बिनी सरसि जा वन्दे मुकुन्द प्रिया मातन् कमले कमलायचाक्षी श्रीविष्णु हृत् कमला विश्वमातः श्रीरोदजे कमल कोमल गर्भगौ shout out.